इन्द्रियाणि हृषीकेशः प्राणान्नारायणोऽवतु। श्वेतद्वीपपतिश्चित्तं मनो योगेश्वरोऽवतु। पृश्निगर्भस्तु ते बुद्धिमात्मानं भगवान् परः। क्रीडन्तं पातु गोविन्दः शयानं पातु माधवः। व्रजन्तमव्याद्वैकुण्ठ आसीनं त्वां श्रियः पतिः। भुञ्जानं यज्ञभुक्पातु सर्वग्रहभयङ्करः। डाकिन्यो यातु धान्यश्च कूष्माण्डायेर्भकग्रहाः। भूतप्रेतपिशाचाश्च यक्षरक्षो विनायकाः। कोटरा रेवती ज्येष्ठा पूतना मातृकादयः। उन्मादाये ह्यपस्।